कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगम त्यक्त्वात्मशुद्धये। कायेन मनसा बुद्ध्या इन्द्रियैः वा सर्वात्मना आत्मशुद्ध्यर्थं सततं संलग्नेभ्यः वार्तावलीदर्शकेभ्यः बद्धाञ्जलिं नमः समर्पयामि। अहमस्मि एषः नीतीश भारद्वाजः, मया च सह अस्ति मम सहयोगिनी लता वशिष्ठः। सर्वात्मना स्वात्मनि शुद्धिभावं संस्थाप्य योग कर्म द्वारा शरीर मनेन्द्रियाणां स्वस्थताम् अवलम्ब्य प्रयासरतान् प्रियवीक्षकान् अहमपि वन्दे। नीतीश, किमस्ति अद्य कार्यक्रमे विशिष्टमिति सर्वादौ दर्शकान् एतदेव सूचयामः। निश्चयेन दर्शकाः, सद्य एव अस्माभिः 10मः अन्ताराष्ट्रियः योगदिवसः परिपालितः। तावत् कथं योगशिक्षा अन्ताराष्ट्रियस्तरे विस्तारमाप्नोति, किं च अस्ति एतस्य माहात्म्यम् इति अद्यतने कार्यक्रमे सविशेषं प्रकाशनार्थम् उपस्थिताः वयम्। बहु सम्यक्। एतेन सममेव देशे विदेशे जायमानानां घटनानां सूचनम् अथ अन्ते चित्ताकर्षकं संस्कृतसङ्गीतादिकमपि भवेत् कार्यक्रमे। तर्हि आयान्तु कार्यक्रमारम्भे सर्वादौ योगपरं सुभाषितं ध्यायन्तु। जो व्यक्ति सभी को समबुद्धि से देखता है, चाहे वे सहृदय हों या मित्र, शत्रु हों या अनजान, मध्यस्थ हों अथवा द्वेष रखने वाले संबंधी, धर्मपरायण हों या पापी, वस्तुतः वही सर्वश्रेष्ठ योगी है। He is a supreme yogi who regards with equal mindedness all men patrons, friends, enemies, strangers, mediators, hateful beings, relatives, the virtuous and the ungodly. योग महात्म्य द्योतकं सुभाषितं श्रुत्वा निश्चयेन इतोपि योग विषये ज्ञातुं मम तु मनः उद्यतं। मन्ये दर्शकाः अपि तथैव अनुभवन्तः स्युः। समुचितमेव। परं योग महात्म्य ज्ञापनात् प्राक् जगति कथं विधाः घटनाक्रमाः आचर्यमाणाः सन्ति, मन्ये एतदपि ज्ञातुं समुत्सुकाः भवेयुः दर्शकाः। सम्यक् स्मारितं। वीक्षकाः, अधुना देश विदेशस्तरीयान् घटनाक्रमान् सवेगं प्रसारयितुं चलामः अस्माकम् अग्रिमं प्रवाहि वार्ता प्रभागं प्रति। संपूर्णे देशे 10मः अन्ताराष्ट्रिय योग दिवसः आचरितं गतः। प्रधानमन्त्री नरेन्द्र मोदी जम्मूकश्मीरस्य श्रीनगरे योग दिवसीय मुख्य कार्यक्रमे उपस्थितः जातः। तत्र योगसत्रावधौ प्रधानमन्त्री मोदी ध्यानेन सह योगाभ्यासम् अपि कृतवान्। तेन उक्तं यत् योगः केवलम् एका विधा एव न, अपि तु एकं विज्ञानमपि अस्ति। अद्यत्वे सम्पूर्णे विश्वे योगं प्रति जनानाम् आकर्षणम् अस्ति वर्धमानम्। बांग्लादेशस्य प्रधानमन्त्री पदासीना शेख हसीना भारतस्य द्विदिवसीय यात्रायाम् अस्ति। शेख हसीनायाः राष्ट्रपतिभवने औपचारिकं स्वागतं जातम्। तत्रैव प्रधानमन्त्री नरेन्द्र मोदी अथ बांग्लादेशस्य प्रधानमन्त्री पदासीना शेख हसीना इत्यनयोः मध्ये नवदिल्ल्यां द्विपक्षीया वार्ता अपि जाता। मोदिनः तृतीय कार्यकालारम्भे समाचरिता मन्त्रिमण्डलोपवेशनस्य प्रथमा मन्त्रणा ग्रीष्मकालिकशस्यानां 14 न्यूनतम समर्थन मूल्यस्य वृद्धेः निर्णयः। महाराष्ट्रे पोतनिर्माणं समेषु राज्येषु अथ केन्द्रशासितप्रदेशेषु प्रयोगशाला निर्माणाय च जाता अत्र स्वीकृतिः। केंद्रीय वित्तमंत्री पदासीना निर्मला सीतारामन वर्या आगामी सामान्यार्थ संकल्पना पत्र संदर्भे अर्थशास्त्रिभिः सह परामर्शपरस्य उपवेशनस्य अध्यक्षतां कृतवती। उपवेशने केंद्रीय वित्त राज्य मंत्री पंकज चौधरी, वित्त सचिवाः, आर्थिक प्रकरणानां, वित्तीय सेवानां विभागानां च सचिवाः, भारत प्रशासनस्य मुख्यार्थिक परामर्शकाः अपि सम्मिलिताः अभवन्। आसप्ताहं दिल्ल्यां तन्निकटवर्ती क्षेत्रेषु च प्रचण्डोष्णताक्रमे वृष्टिकारणात् जनाः आतपात् शान्तिम् अनुभूतवन्तः। दक्षिण भारतस्य कर्णाटक केरल राज्ययोः अत्यधिक वृष्टेः रक्तसञ्चेतना तावत् ऋतुविज्ञान विभागेन ख्यापिता अस्ति।
संयुक्त राज्य अमेरिका देशस्य न्यायालयेन गृहजन्य हिंसा प्रकरणानि संवीक्ष्य भुशुण्डिशस्त्रे प्रतिबन्धः कृतः। अवधेयं यत् दक्षिणवर्तिनि अर्कान्सस् इत्यत्र एकस्मिन् आपणे गोलिकावर्षण प्रकरणे 3 जनाः मृताः, 10 जनाः च व्रणिताः जाताः। 20-20 विश्वचषक प्रतियोगितायां शीर्षाष्ट स्पर्धासु उपान्त्यचक्रे सर्वेषां दलानाम् उत्कृष्ट प्रदर्शनं दृष्टिपथे आयाति। एतस्मिन् भव्य प्रदर्शनक्रमे भारतीयदलम् अफगानिस्तानदलं पराजित्य शीर्षत्वं भजते। अथ आगामि क्रीडाः जेतुं सर्वसम्भव प्रयासेन सह सज्जमस्ति। नीतीश, विभिन्न क्षेत्रगताभिः घटनाभिः सहैव प्रवाहि वार्तासु अन्ताराष्ट्रिय स्तरे योग दिवसायोजनपरा वार्ता अपि प्रसारितं गता। आम जानामि। न केवलं भारते एव प्रत्युत सम्पूर्णे अपि विश्वे ऋषिभिः प्रदत्ता हि एषा योगशिक्षा अनुदिनं प्रसरति इति तु वयं जानीमः एव। दर्शकाः तावत् सकले अपि विश्वे कथं परिपालितं गतः 10मः अन्ताराष्ट्रियः योगदिवसः इति अवगन्तुमेव अत्र प्रस्तुमः योगायोजनपरं वृत्तविशेषम् एतम्। बुद्धियुक्तो जहातीह उभे सुकृत दुष्कृते तस्माद् योगाय युज्यस्व योगः कर्मसु कौशलम्। नूनं संस्कृता योगविद्या भौतिक शरीरस्य मानसिक चेतनायाः च सम्मेलनस्य प्रतिनिधित्वं समाचर्य सकलविधं स्वास्थ्यं प्रापयति। ऋषिभिः जनजीवन हितचिन्तनं ध्यात्वा प्रदत्तायाः अनेक शताब्दी पुरातन भारतीय योग परम्परायाः योगविद्यायाः च वर्तमान समये आवश्यकतां तदनु पुनः प्रसारम् उद्दिश्य प्रधानमन्त्रिणा नरेन्द्र मोदिना विधीयमानाः प्रयासाः निश्चयेन सन्ति वर्तमान समाजाय अतीव कल्याणकराः। योग मन व शरीर, विचार व कर्म, संयम व उपलब्धि की एकात्मता का तथा मानव व प्रकृति के बीच सामंजस्य का मूर्त रूप है। यह स्वास्थ्य व कल्याण का समग्र दृष्टिकोण है। आइए हम एक अंतर्राष्ट्रीय योग दिवस को आरंभ करने की दिशा में कार्य करें। मानव जीवने योगस्य सुपरिणामात्मकं प्रभावं परिलक्ष्य प्रधानमन्त्रिणः मोदिनः प्रयासपुरस्सरं विगतेभ्यः 10 वर्षेभ्यः अधिविश्वं व्यापकस्तरे योगदिवसः सोत्साहं समाचर्यते। तावत् ऐषमः अन्ताराष्ट्रिय योगदिवसः अपि जून मासस्य 21 दिनाङ्के एव आयोजितं गतः। अत्रान्तरे मुख्यः कार्यक्रमः प्रधानमन्त्रिणः नरेन्द्र मोदिनः अध्यक्षतायाम् अष्टाङ्गयोग प्रवर्तकस्य पतञ्जल मुनेः जन्मभूमौ जम्मूकश्मीरे भव्यतया समाचरितः, यत्र अनेकैः मन्त्रिभिः अधिकारिभिः सममेव प्रभूतसंख्यायां योगप्रशिक्षकाः, योगप्रशंसकाः, छात्राः, सामान्यजनाः च योगाभ्यासं कृतवन्तः। योग सेल्फ के लिए जितना जरूरी है, जितना उपयोगी है, जितनी ताकत देता है, उसका विस्तार सोसाइटी को भी फायदा करता है। और जब सोसाइटी को लाभ होता है तो सभी मानव जात को लाभ होता है, विश्व के हर कोने में लाभ होता है। प्रवर्तमान वर्षीय योग दिवसस्य मुख्यः विषयः आसीत् स्वात्मने समाजाय च योगः इति। ऐषमः अन्ताराष्ट्रिय योग दिवसस्य उत्साहः देशस्य पृथक् पृथक् भागेषु अवलोकितं गतः, यत्र राष्ट्रपतिः, केन्द्रीयमन्त्रिणः, विभिन्न राज्यानां मुख्यमन्त्रिणः, सैनिकाः अथ सामान्यजनाः अपि योगाभ्यासं कृतवन्तः। स्वस्थ संतुलित जीवन शैली परिचायिकाः ध्यानयोगेन मानसिक शान्ति सुपरिणामात्मक विचारोत्पादिकाः भारतीय संस्कृत्या संयुक्ताः एताः योगक्रियाः साम्प्रतम् अधिविश्वं सन्ति प्रसर्यमाणाः।
जीवने योगस्य माहात्म्यम् अनुभूय प्रभावितेन सम्पूर्ण विश्वेनापि ऐषमः अन्ताराष्ट्रिय योग दिवसः व्यापकस्तरे समाचर्य सामूहिकस्तरे योगाभ्यासः कृतः। अन्ताराष्ट्रिय योग दिवसायोजनस्य उद्देश्यं सकले अपि संसारे योगाभ्यासद्वारा प्राप्यमाणानां विविधलाभानां विषये जागरूकतावर्धनम् इति निश्चप्रचम्। भारतीया संस्कृति परिचायिका शान्तिदा कर्मसु कुशलता प्रदायिका हि एषा योगविद्या शारीरिक मानसिक लाभेन सममेव पर्यटन शिक्षादि क्षेत्रेषु संयुज्य आजीविका वर्धने अपि महती सहायदा अस्ति इति अस्माभिः अवधार्य निश्चयेन योगं समाश्रयणीयम्। वार्तावली वृत्तं डीडी न्यूज़। कालार्थ कर्मणाम योगो हीन मिथ्याति